यते सहस्रनरथा जस्ते विरागहि नियत्वान् समापितये नियत्वान् वायवागह्ययम् शुक्र आयामिते गन्ताज सन्वतो ग्रहम् शुक्रस्यात्यगमाशर इन्द्रवायो नियत्वातः आयातम् पिबातम् नरा अयम् वाम् मित्रावरुण सुतस्सो मारुता वृधा मम देहश्रोतम् भवम् राजानावनाभिद्रुह ध्रुवे सदस्युत्तमे सहस्रस्थोण आशाते तासम् राजा घृतासूति आदित्यादानु नस्पति सचेथे अनावः परम् गोमादूषुणा सत्याश्वा वद्यातमश्विना वर्ति रुद्रा नृपायम् नयत्परो नान्तार आददर्शत्रजन्वसु दुःशंसोमर्त्यो रिपुः तान आवोढमश्विन रयम् पिशङ्गा सिन्दृशम् धिष्ण्यावरिभोविदम् इन्द्रो अङ्गमहद्भयमभीषदपाचुच्यवत् स हि स्थिरोऽभिचर्षणिः इन्द्रश्च मृणयासिनो ननः पश्चादघन्नाशत् भद्रम् भावातिनः पुरः इन्द्र आशाभ्यस्परि सर्वाभ्य अभायम् करत् जयता शत्रोन् विचर्षणिः विश्वे देवास आगात श्रृणुताम इदम् भवम् एतम् बर्हिर्निषीदताम् तीव्रो भौमधूमाङ्गयम् श्रोत्रेषु मत्सरः एतम् पीबत काम्यम् इन्द्रज्येष्ठमरुद्गणः देवासः पूषारातयः विश्वे मम श्रुताहवम् अम्बितमे नदीतमे देवीतमे सरस्वती अप्रशस्ता इवस्मसि प्रशस्तभं वनस्कृति त्वे विश्वा सरस्वतिश्रितायोंषि देव्याम् श्रोत्रेषु मत्स्व प्रजान्ते विदिदिग्भिनः इमा ब्रह्मा सरस्वति जुषस्व वाजिनीवती या ते मन्मागृत्समदारुतावरिप्रिय देवेषु जुह्वाती प्रेता यज्ञस्य शम्भुवा युवामिधा वृणीमहे अग्निञ्चाहव्यवहारम् द्यावानः पृथिवी इमम् सिद्धमद्यदि विस्पृशम् यज्ञम् देवेषु यच्छताम् आवामुपस्तामद्रुह देवासीदन्तु यज्ञियाः इहाद्य सोमपीतये शतमानम् भवति शतायः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति हरिः ओम्।